ओम नमो ब्रह्मण्यदेवाय गो ब्रह्मणहिताय च जगद्गताय कृष्णाय गोविन्दाय नमो नमः। ओम सतिना इन्द्रो वृषसवाः सतिनः भूरिका विश्ववेदाः सतिनिचारिको हरिचरेमहे सतियो बृहस्पतिः तं जगद्वा मरुदः वृष्णिमातरः सुभञ्जावानो विदते सुजन्मया अग्निदेवानवः सूरजश्चो विश्वेनो देवा अवसागमन्यः भद्रं कर्णेभिः शृणुयामदेवा भद्रं पश्येमाक्षभिजागत्राः स्तुवागुंदस्तनो ध्रुवसेमहि देवहितं अग्नायुः सनदो देवा यत्रासकाय जलसन्दतो नाम पुत्रासो जलविदरो भवन्ति मानो मर्यादे युर्गन्धोहो हरितिरङ्गरिषहरितिर्माता सपिता सपुत्रः अदितिः पञ्चजनः अदितिर्ममोहौ शान्तिरं दर्शगुं शान्तिः पृथ्वी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः वसुभ्यः सुशान्तिर्भवतु सर्वादिश सुशान्तिर्भवतु ॐ सहस्रशीर्षः मुरुखः सहस्राक्षः सहस्रपादशभूमिकं सर्वतस्कृतवाक्यधिकदशं कुलं वर्गैर्वेदकं सर्वं च श्रुतं च सानो यदं नेनादिरोहतिं नेतावानस्य महिमातो ध्यानश्च परकाभागो सर्वभूतानि त्रिपादशाव्रतं गिरिः त्रिपादोद्भवदैत्वरकः पादोस्येहा भवन्मुनः ततो भगवन् जग्रामसासेनादनेरभिस्ततो विराजयतो विराजो अधिपुरुषः स जातो ददरिषद पश्चात् भूमिमतो पुरः तस्मात् सर्वभूतः
समृतं जगदाजं वसोस्ताश्च गृहे वायव्यः ग्राम्यस्य जे तस्मात् सर्वभूतः सामानि जगिरे छन्दार्गुंसे जगिरे तस्मात् तस्मात् तजे केशो भयाधतः गावो यजगि तस्मात् जाता यजावयः तं जगं गणेगे प्रोचं पुरुषं जातमग्रतः तेन देवालयं च सत्यादकयस्य पुरुषं ददतो गतिधामकल्पयन्ना भवन्त्यस्यासिजगं किमोरो पादावचे बोला अम्बे महारानी की जय।